प्रातर्भजामि शिवमेकमनन्तमाद्यं वेदान्तवेद्यमनघं पुरुषं महान्तं नामादिभेदरहितं षड्भावशून्यं संसाररोगहरमौषधमद्वितीयम्। नमः शिवाय। सर्वेभ्यो नमः। प्रिय विद्यार्थिनः, गतदिने अस्माभिः बुद्धेः अष्टभावानां विषये विस्तरेण ज्ञातम्। सम्प्रति अग्रे कथ्यते यत् एतेषां भावानां निमित्तानां नैमित्तिकानि कानि भवन्ति, अर्थात् तेषां कार्याणि कानि भवन्ति। तर्हि तस्मिन्नेव विषये अग्रे कारिकायां किमुच्यते पश्यन्तु। धर्मेण गमनम् ऊर्ध्वं गमनम् अधस्तात् भवत्यधर्मेण ज्ञानेन चापवर्गो विपर्ययात् इष्यते बन्धः। अत्र चतुर्णां भावानां विषये उक्तम्। अग्रिमायां कारिकायां चतुर्णां विषये उच्यते। अद्य द्वयमपि वयं पठामः। तर्हि अत्र अन्वयं पश्यन्तु। धर्मेण ऊर्ध्वं गमनं भवति, अधर्मेण अधस्तात् गमनं भवति, ज्ञानेन अपवर्गो भवति, विपर्ययात् बन्धः इष्यते। सरलभाषया ईश्वरकृष्णेन सांख्यकारिका विरचिता, अतः भवन्तः अर्थं तु तत्क्षणं ज्ञातुं शक्नुवन्ति। विशेषरूपेण किञ्चित् व्याख्यानं करोमि। किमुक्तं? धर्मेण ऊर्ध्वगमनं भवति। अत्र ऊर्ध्वगमनं नाम किम् इति ज्ञातव्यम्। द्युप्रभृतिषु स्वर्गादिषु गमनं भवति। ऊर्ध्वलोकाः के? महः, जनः, तपः, एवं सत्यलोकः, एवं पुराणेषु अपि वर्णनं वर्तते। पुनश्च दर्शनेषु अपि एतेषां लोकानां विवेचनं प्राप्यते। एते ऊर्ध्वलोकाः। अधोलोकाः के? अतल, वितल, सुतल, तलातल, महातल, रसातल, पातालाख्या लोकाः अधोलोकाः ग्राह्याः। तर्हि ऊर्ध्वगमनं भवति, ऊर्ध्वलोकेषु गमनं भवति धर्मेण। अधर्मेण विपरीतम्, अर्थात् अधस्तात् गमनम् अधोलोकेषु। इदानीं मया सूचितं सप्तलोकानां नामानि मया उक्तानि। अतल, वितल, सुतल, तलातल, महातल, रसातल, पातालाख्या लोकाः अधोलोकाः इति। तर्हि अधर्मेण एतेषु गमनं भवति। अग्रे उच्यते ज्ञानेन अपवर्गो भवति। ज्ञानं नाम किम्? अत्र प्रकृतिपुरुषयोः भेदज्ञानं, तदेव तत्त्वज्ञानं। तस्मात् ज्ञानात् अपवर्गस्य प्राप्तिर्भवति। अपवर्गः अर्थात् दुःखानाम् आत्यन्तिकनिवृत्तिर्जायते। प्रथमां कारिकां स्मरन्तु। तत्र सूचितमासीत् न केवलम् ऐकान्तिकम् अपि तु आत्यन्तिकं निवृत्तिः। अतः स एव अपवर्गः इति। विपर्ययात् अर्थात् ज्ञानात् न अपि तु तस्य विपर्ययात्, ज्ञानस्य विपर्ययात् अर्थात् अज्ञानात्, अतत्त्वज्ञानात् किं भवति? बन्धः भवति। विपर्ययात् बन्धः इष्यते। अत्र बन्धविषये किञ्चित् अवगच्छामः। भाष्येषु टीकासु यद् वर्णितम् अस्ति तत्। बन्धः त्रिविधः: प्राकृतिकः, वैकृतिकः, दक्षिणाबन्धश्च। अत्र एतेषां नूतनपारिभाषिकशब्दानाम् अपि भवन्तः अर्थम् अवगच्छन्तु। प्राकृतिकः बन्धः कदा भवति? केषां भवति? तर्हि उक्तं ये प्रकृतिम् उपासते तेषां प्राकृतिकबन्धः, अर्थात् प्रकृतौ चेतनतत्त्वस्य लयात्मको यो बन्धः स एव प्राकृतिको बन्धः। प्रकृतिभक्तानां मरणान्तकाले प्रकृतो एव लयो जायते।
एते प्रकृतिलीनाः कथ्यन्ते। अग्रे वयं ज्ञास्यामः वैराग्यात् प्रकृतिलयः। तर्हि बन्धः भवति अज्ञानेन। पुनः यदि वैराग्यभावः वर्तते चेत् तत्रैव लयोऽपि जायते इति। पुराणेषु उक्तमस्ति सहस्रमन्वन्तरपर्यन्तं एते बन्धनम् अनुभवन्ति, एते प्रकृतिलीनाः। अग्रे द्वितीयः बन्धः वर्तते वैकृतिकबन्धः। तर्हि भवन्तः जानन्ति एव विकाराः के? प्रकृतेः विकारभूताः महत्तत्त्वादयः। तान् विकारान् ये उपासन्ते तेषां वैकृतिकबन्धः जायते। विकारेषु प्रकृतौ चेतनस्य लयात्मको बन्धो वैकृतिको बन्धो, अर्थात विकारेषु एव एते लयं कुर्वन्ति। केषां? प्रकृतेः चेतनस्य च। अतः एतेषां बन्धः कीदृशः भवति? वैकृतिकबन्धः। एते विदेहाः कथ्यन्ते। पुनरपि एतेषां जन्म भवति, एते आविर्भवन्ति स्वस्व अदृष्टानुसारं। तर्हि प्रकृतिलीनाः विदेहाः च। तृतीयाः भवन्ति दक्षिणाबन्धयुक्ताः, अर्थात् यागादौ सुवर्णादिद्रव्यदक्षिणादानेन यत् फलं लभ्यते तत् पुण्यभोगाय स्वर्गीयशरीरादौ अवस्थानात्मको बन्धो दक्षिणाबन्धः। सामान्यरूपेण अवगच्छन्तु, दक्षिणादानादिपुण्येन प्राप्तो बन्धः दक्षिणाबन्धः। वयं सामान्यमनुष्याः किं कुर्मः? एवमेव कुर्मः। एतेन कार्येण वयं पुण्यमर्जयामः। ये पुरुषस्वरूपं न जानन्ति, तत्त्वं न अवगच्छन्ति, येषां ज्ञानं नास्ति, ये अज्ञानिनः वर्तन्ते, तेषां कामोपहितानां जनानां दक्षिणाबन्धः जायते इति। अतः अत्र मया लिखितः त्रिविधः बन्धः। तर्हि अत्र विशेषविवेचनम् आसीत्, तन्मया सूचितं, भवद्भिर्ज्ञातं। हिन्दीभाषायामपि किञ्चित् सूचयामि। बुद्धि के 8 भाव आपने देखे: धर्म, अधर्म, ज्ञान, अज्ञान, वैराग्य, अवैराग्य, ऐश्वर्य और अनैश्वर्य। अब इस कारिका में यह बताया गया है कि इन भावों के जो कार्य हैं वे क्या हैं। तो स्पष्ट हो जाता है वैसे तो कारिका की सरल भाषा में कि धर्मेण गमनम ऊर्ध्वम, धर्म से ऊर्ध्व लोकों में गमन होता है। जो मनुष्य धर्म का आचरण करता है वह ऊर्ध्व लोकों को प्राप्त करता है। ऊर्ध्व लोक क्या है, इस विषय में भी हमारी चर्चा हुई। तो जो ये मृत्यु लोक है, इसके ऊपर भी लोकों की सत्ता है और इसके अधः भी लोकों की सत्ता है। तो जब धर्म का आचरण होता है तो ऊर्ध्व लोकों की प्राप्ति होती है, अधर्म के आचरण से अधोलोकों की प्राप्ति होती है, अतल वितल सुतल इत्यादि। और ज्ञान के द्वारा मोक्ष की प्राप्ति होती है और अज्ञान से बंधन की प्राप्ति होती है। ये बंध 3 प्रकार के थे, इनके विषय में हमने विस्तार से जाना था। तो आप इस बात का अर्थ समझे कि ऊर्ध्व लोक अर्थात क्या, अधोलोक अर्थात क्या, और जो ये धर्म, अधर्म, ज्ञान और अज्ञान है, इनका कार्य क्या है, इनसे किस निमित्त की प्राप्ति होती है। ज्ञान जब हो जाता है, प्रकृति और पुरुष में भेद है, तब पुरुष अपनी सत्ता में अवस्थित होता है। इन पंचविंशति तत्वों के तत्व ज्ञान से ही मोक्ष प्राप्त होगा। यह आरंभ में ही प्रतिज्ञा वचन कहा जा चुका है सांख्य शास्त्र के द्वारा। तो यह जो तत्व ज्ञान है, यह अपवर्ग को प्राप्त कराता है। तो इस तरह का जो विवेचन है वह इस कारिका में हमें देखने को मिलता है कि जो बुद्धि का एक एक भाव है वह क्या फल देता है। और जब ज्ञान का विपर्यय हो जाता है, अर्थात अज्ञान की स्थिति होती है, तो अनेक प्रकार के बंधन प्राप्त होते हैं, अर्थात बंधन अज्ञान जन्य है।
अब बंधन के विषय में जो विशेष बात हमने कही उसे भी संक्षेप में कह देती हूँ कि ये बंधन 3 प्रकार के कहे गए हैं। पुराणों में भी इनका विवेचन प्राप्त होता है और वे हैं प्राकृतिक, वैकृतिक और दक्षिणा बंध। प्राकृतिक बंध उनका होता है जो मनुष्य इस प्रकृति को ही आत्म तत्व मान लेता है और उस प्रकृति की ही उपासना करता है। तो वस्तुतः वह सामान्य मनुष्य से तो कुछ उत्कृष्ट है, किंतु फिर भी ये जो अंतिम ज्ञान की जो पराकाष्ठा है वह नहीं है। तो यह अभी उस पुरुष तत्व, परम तत्व तक नहीं पहुंचा, अपितु प्रकृति को ही सब कुछ मानकर उसी की उपासना कर रहा है। तो ऐसे जो साधक होते हैं उनका बंधन प्राकृतिक बंध कहलाता है। और जो दूसरा बंध कहा, वैकृतिक बंध, वे विकारों की उपासना करते हैं। विकार अर्थात प्रकृति के विकार, महत तत्व से लेकर जो पंचमहाभूत तक की सृष्टि है वह विकार है, उसकी उपासना करते हैं। उन्हें वैकृतिक बंध होता है, अर्थात उन्होंने तत्वों को जाना तो, लेकिन वे प्रकृति के स्वरूप तक भी नहीं पहुंचे, वे विकारों की उपासना में ही रत हैं। इसीलिए ये कहलाते हैं वैकृतिक बंध से युक्त साधक। और दक्षिणा बंध उन्हें होता है जो कि यज्ञ यागादि कार्यों में दान दक्षिणा आदि देते हैं और उससे पुण्य का अर्जन करते हैं, और उस पुण्य के फलस्वरूप इन्हें कुछ उपलब्धियां प्राप्त होती हैं। वे अपनी कामनाओं की पूर्ति में आसक्त रहते हैं और यह आसक्ति ही उनके बंधन का कारण होती है। तो इस प्रकार से ये 3 बंधों को हमने जाना, और ये जो बुद्धि के 8 भाव हैं उनमें से 4 पर हमारी चर्चा हुई, धर्म, अधर्म, ज्ञान और विपर्यय अर्थात अज्ञान, ज्ञान का विपर्यय। अग्रे पश्यामः, इतोपि एकां कारिकां पठामः। तत्र किं कथ्यते पश्यन्तु। वैराग्यात् प्रकृतिलयः, संसारो भवति राजसाद् रागात्, ऐश्वर्यात् अविघातो, विपर्ययात् तद् विपर्यासः। अत्र अन्वयं पश्यन्तु। वैराग्यात् प्रकृतिलयः भवति, अत्र पश्यन्तु, वैराग्यात् प्रकृतिलयः, राजसात् रागात् संसारः भवति, ऐश्वर्यात् अविघातो भवति, विपर्ययात्, विपर्ययात् अर्थात ऐश्वर्यस्य विपर्ययात् अर्थात अनैश्वर्यात् तद् विपर्यासः भवति। एवं चतुर्णां भावानां विषये उक्तम्। वैराग्यात् प्रकृतिलयः भवति, इदानीमेव प्राकृतिकबन्धविषये भवद्भिर्ज्ञातम्। अर्थात अस्यां दशायां प्रकृतौ तत्कार्येषु महत्तत्वादिषु लयो जायते, सूक्ष्म शरीर मात्रेण सह तत्र प्रवेशो जायते। हाँ, लय काल समापनेन पूर्व उपार्जित दृष्टानुसारं सूक्ष्म शरीरं पुनराविर्भवति, अर्थात सूक्ष्म शरीरं पुनः स्थूल शरीरं धारयति, पुनर्जन्म तु भवत्येव। अतएव एते प्रकृतिलीनाः कथ्यन्ते। अग्रे कथ्यते राजसात् रागात् संसारः। रजोगुणः दुःखस्य हेतुः भवति। अत्र लिखितमपि रागः रजोमयः, अतः राजसाद् रागाद् वारं वारं जन्म मरण चक्रं लभते, पुनरपि जननं पुनरपि मरणम्, एवं आवागमनं वारं वारं भवति। यदा अवैराग्यः भवति, अवैराग्यः अर्थात रागः। अग्रे कथ्यते ऐश्वर्यात् अविघातो भवति। अविघातः कस्य? तर्हि स्पष्टीकृतं टीकाकारेण पुनश्च भाष्यकारेण यत् इच्छानाम् अविघातः।
कदापि एवं न भवति यत् इच्छापूर्तिः न जायते। यदा ऐश्वर्यः लभते तदा सर्वदा इच्छानां पूर्तिः भवति इति। तस्मात् विपर्ययात् अर्थात् अनैश्वर्यात् किं भवति? कदापि इच्छापूर्तिः न भवति, इच्छानां हननं जायते। अतः उक्तं विपर्ययात् तद् विपर्यासः भवति इति। तर्हि भवद्भिर्ज्ञातम् अस्यां कारिकायां पुनः पूर्वकारिकायां च बुद्धेः अष्टभावानां कार्याणि उक्तानि। एतेषु अष्टभावेषु ज्ञानं मोक्षकारकम्, अन्ये तु बन्धने एव पातयन्ति। इदानीं विवरणे श्रुतवन्तः एव। इतोपि अत्र अनेन रेखाचित्रेण अपि पश्यन्तु, उभयत्रापि किम् उक्तं। तर्हि सामान्यविषयः निमित्तानाम् अष्टभावानां, बुद्धेः अष्टभावानां नैमित्तिकानि अर्थात् कार्याणि। अत्र भावाः लिखिताः धर्म अधर्म ज्ञानम् अज्ञानं वैराग्यः रागः ऐश्वर्यम् अनैश्वर्यम्। इदानीं पश्यन्तु, धर्मेण किं भवति? ऊर्ध्वगमनम्। अधर्मेण किं भवति? अधस्तात् गमनम्। ज्ञानेन अपवर्गः, अज्ञानात् बन्धः भवति, वैराग्यात् प्रकृतिलयः जायते, रागात् संसारः लभते, वारं वारं जन्म भवति मृत्युः भवति। एवं ऐश्वर्यात् अविघातः, इच्छायाः अविघातः भवति, अर्थात् कदापि हननं न जायते। अनैश्वर्यात् इच्छायाः विघातः जायते, अर्थात् इच्छापूर्तिः न भवति इति। तर्हि अनेन क्रमेण भवन्तः संक्षेपेण एतत् सर्वं ज्ञातवन्तः यत् बुद्धेः अष्टभावानां कार्याणि कानि भवन्ति। एवं रेखाचित्रं स्मरन्तु। अनेन माध्यमेन भवतां अन्तःकरणे एतस्य स्मरणं भवति। पुनश्च शीघ्रं परीक्षाकाले भवतां बुद्धौ पुनः स्फुरति यत् अस्यां कारिकायां किमुक्तम् आसीत्। अतः अनेन क्रमेण भवन्तः पठन्तु। अग्रे बुद्धिसर्गं द्रक्ष्यामः। तत्र सूक्ष्मदृष्ट्या 50 भेदाः कथ्यते बुद्धिसर्गस्य। तस्मिन् विषये श्वः पठामः। तर्हि अद्य एतावत् पर्याप्तम्। धन्यवादः।